वरुणः पाशहस्तश्च सोमादित्यो तथैव च अश्विनौ च महात्मानौ मरुतः शर्व एव च। ॐ वरुणः पाशहस्तश्च सोमादित्यो तथैव च अश्विनौ च महात्मानौ मरुतः शर्व एव च। ॐ वरुणः पाशहस्तश्च सोमादित्यो तथैव च अश्विनौ च महात्मानौ मरुतः शर्व एव च। ॐ वरुणः पाशहस्तश्च सोमादित्यो तथैव च अश्विनौ च महात्मानौ मरुतः शर्व एव च। ॐ वरुणः पाशहस्तश्च सोमादित्यो तथैव च अश्विनौ च महात्मानौ मरुतः शर्व एव च। ॐ वरुणः पाशहस्तश्च सोमादित्यो तथैव च अश्विनौ च महात्मानौ मरुतः शर्व एव च। ॐ वरुणः पाशहस्तश्च सोमादित्यो तथैव च अश्विनौ च महात्मानौ मरुतः शर्व एव च। ॐ वरुणः पाशहस्तश्च सोमादित्यो तथैव च अश्विनौ च महात्मानौ मरुतः शर्व एव च। ॐ वरुणः पाशहस्तश्च सोमादित्यो तथैव च अश्विनौ च महात्मानौ मरुतः शर्व एव च। ॐ वरुणः पाशहस्तश्च सोमादित्यो तथैव च अश्विनौ च महात्मानौ मरुतः शर्व एव च। ॐ वरुणः पाशहस्तश्च सोमादित्यो तथैव च अश्विनौ च महात्मानौ मरुतः शर्व एव च। ॐ